ॐ शतमानं भवति भवति शतमानगुं शतमानं भवति शतायुः शतायुर्भवति शतमानगुं शतमानं भवति शतायुः शतमानमिते शतमानं भवति शतायुर्शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः शतमानं भवति भवति शतमानगुं शतमानं भवति शतायुः शतायुर्भवति शतमानगुं शतमानं भवति शतायुः शतमानमिते शतमानं भवति शतायुर्शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः शतमानं भवति भवति शतमानगुं शतमानं भवति शतायुः शतायुर्भवति शतमानगुं शतमानं भवति शतायुः शतमानमिते शतमानं भवति शतायुर्शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुर्शतायुः पुरुषः शतेन्द्रियः